नखानामुद्योतैः नवनलिनरागं विहसतां कराणां ते कान्तिं कथय कथयामः कथमु मे कयाचिद्वा साम्यं भजतु कलयाहं तकमलं यदि क्रीडल्लक्ष्मी चरणतललाक्षारसचणम् नखानामुद्योतैः नवनलिनरागं विहसतां कराणां ते कान्तिं कथय कथयामः कथमु मे कयाचिद्वा साम्यं भजतु कलयाहं तकमलं यदि क्रीडल्लक्ष्मी चरणतललाक्षारसचणम् नखानामुद्योतैः नवनलिनरागं विहसतां कराणां ते कान्तिं कथय कथयामः कथमु मे कयाचिद्वा साम्यं भजतु कलयाहं तकमलं यदि क्रीडल्लक्ष्मी चरणतललाक्षारसचणम् नखानामुद्योतैः नवनलिनरागं विहसतां कराणां ते कान्तिं कथय कथयामः कथमु मे कयाचिद्वा साम्यं भजतु कलयाहं तकमलं यदि क्रीडल्लक्ष्मी चरणतललाक्षारसचणम् नखानामुद्योतैः नवनलिनरागं विहसतां कराणां ते कान्तिं कथय कथयामः कथमु मे कयाचिद्वा साम्यं भजतु कलयाहं तकमलं यदि क्रीडल्लक्ष्मी चरणतललाक्षारसचणम् नखानामुद्योतैः नवनलिनरागं विहसतां कराणां ते कान्तिं कथय कथयामः कथमु मे कयाचिद्वा साम्यं भजतु कलयाहं तकमलं यदि क्रीडल्लक्ष्मी चरणतललाक्षारसचणम् नखानामुद्योतैः नवनलिनरागं विहसतां कराणां ते कान्तिं कथय कथयामः कथमु मे कयाचिद्वा साम्यं भजतु कलयाहं तकमलं यदि क्रीडल्लक्ष्मी चरणतललाक्षारसचणम् नखानामुद्योतैः नवनलिनरागं विहसतां कराणां ते कान्तिं कथय कथयामः कथमु मे कयाचिद्वा साम्यं भजतु कलयाहं तकमलं यदि क्रीडल्लक्ष्मी चरणतललाक्षारसचणम् नखानामुद्योतैः
नवनलिनरागं विहसतां कराणां ते कान्तिं कथय कथयामः कथमु मे कयाचिद्वा साम्यं भजतु कलयाहं तकमलं यदि क्रीडल्लक्ष्मी चरणतललाक्षारसचणम् नखानामुद्योतैः नवनलिनरागं विहसतां कराणां ते कान्तिं कथय कथयामः कथमु मे कयाचिद्वा साम्यं भजतु कलयाहं तकमलं यदि क्रीडल्लक्ष्मी चरणतललाक्षारसचणम् नखानामुद्योतैः नवनलिनरागं विहसतां कराणां ते कान्तिं कथय कथयामः कथमु मे कयाचिद्वा साम्यं भजतु कलयाहं तकमलं यदि क्रीडल्लक्ष्मी चरणतललाक्षारसचणम् नखानामुद्योतैः नवनलिनरागं विहसतां कराणां ते कान्तिं कथय कथयामः कथमु मे कयाचिद्वा साम्यं भजतु कलयाहं तकमलं यदि क्रीडल्लक्ष्मी चरणतललाक्षारसचणम् नखानामुद्योतैः नवनलिनरागं विहसतां कराणां ते कान्तिं कथय कथयामः कथमु मे कयाचिद्वा साम्यं भजतु कलयाहं तकमलं यदि क्रीडल्लक्ष्मी चरणतललाक्षारसचणम् नखानामुद्योतैः नवनलिनरागं विहसतां कराणां ते कान्तिं कथय कथयामः कथमु मे कयाचिद्वा साम्यं भजतु कलयाहं तकमलं यदि क्रीडल्लक्ष्मी चरणतललाक्षारसचणम् नखानामुद्योतैः नवनलिनरागं विहसतां कराणां ते कान्तिं कथय कथयामः कथमु मे कयाचिद्वा साम्यं भजतु कलयाहं तकमलं यदि क्रीडल्लक्ष्मी चरणतललाक्षारसचणम् नखानामुद्योतैः नवनलिनरागं विहसतां कराणां ते कान्तिं कथय कथयामः कथमु मे कयाचिद्वा साम्यं भजतु कलयाहं तकमलं यदि क्रीडल्लक्ष्मी चरणतललाक्षारसचणम् नखानामुद्योतैः
नवनलिनरागं विहसतां कराणां ते कान्तिं कथय कथयामः कथमु मे कयाचिद्वा साम्यं भजतु कलयाहं तकमलं यदि क्रीडल्लक्ष्मी चरणतललाक्षारसचणम्।